नमस्कारः छात्रः पूर्वपाठे तिङन्तानां प्रयोगानां ज्ञानम् अभवत्। अधुना पठनीया विषयाः सन्ति। संस्कृत आङ्ग्ल उभयोरपि भाषयोः वाक्ये कर्ता प्रमुखः अस्ति। क्रियापदं कर्तुः लिङ् पुरुष वचनानि अनुसरति। संस्कृतभाषायाम् आङ्ग्लभाषायाः समं त्रयः पुरुषा लिङ्गाश्च परं वचने वैमित्यं वर्तते। वाक्ये विशेषण विशेषयोः वाच्यानां च प्रयोगस्यापि नियमाः सन्ति। एषां चर्चाम् अत्र कुर्मः। कर्ता क्रिययोः समन्वयः कथं क्रियते? विशेषण विशेषयोः समन्वयं च कथं करणीयम् इति विषये अधिगमिष्यामः। वाच्यानां प्रयोगस्य विषये अपि अधिगमिष्यामः। संस्कृतभाषायां कारकाणां विभक्तीनां च प्रयोग नियमान् ज्ञास्यामः। अनुवादविधि। वाक्ये सर्वप्रथमं कर्तारं पश्यतु। कर्तुः पुरुषं वचनं च पृथक् स्थाने लिखत। तदनन्तरं क्रियां गृह्णन्तु। क्रियायाः प्रथमं धातुं निश्चित्य कालानुसारेण लकारं लिखत। तदनु उपरि लिखितं कर्तुः पुरुषवचनयोः रूपं लिखत। उभयोरपि भाषयोः कर्ता क्रिययोः समन्वयः वर्तते। मध्यागतानां शब्दानाम् अनुवादं कर्तुं समये प्रथमम् उपपद विभक्तीनां प्रयोगं द्रष्टव्यं। तदनन्तरं शब्दानां क्रियया सह कीदृशसम्बन्धः इति आकल्य ते विभक्तयः प्रोक्तव्याः। लट्लकारस्य प्रयोगं कथं स्यात्? ही गोज़्। आङ्ग्लभाषाया अस्मिन् वाक्ये ही स कर्ता अस्ति। अयं प्रथमपुरुषः एकवचनं चास्ति। गोज़् इति पदाय संस्कृतभाषायां गम धातु वर्तते। इदं वर्तमानकालं प्रकटयति, अतः लट्लकारस्य क्रिया भवति। कर्ता प्रथमपुरुषस्य एकवचने विद्यते, अतः पदं भवेत् गच्छति। आङ्ग्लभाषायां क्रियायाः प्रथमपुरुषम् एकवचने क्रियया सह es युज्यते, अतः गोज़् प्रयुक्त अस्ति। इत्थं ही गोज़् स गच्छति। अतः संस्कृतभाषायां कर्ता यदा प्रथमपुरुषस्य एकवचने भवेत् तदा धातोः लकारः अपि प्रथमपुरुषस्य एकवचने स्यात्। यदा कर्ता उत्तमपुरुषस्य द्विवचने बहुवचने वा तदा लकारोऽपि उत्तमपुरुषस्य द्विवचने बहुवचने वा भवेत्। परं कदाचित् धातुलकारस्य पुरुषवचनयोः निर्धारणे विचिकित्सा भवेत्, तदा केचित् नियमा ध्यातव्या। क्रियापदे वचनस्य प्रयोगनियमः। यदा च एण्ड् आङ्ग्लभाषायाम् इति अव्ययेन युक्तानि द्वयाधिकं वा भिन्नवचनानि संज्ञापदानि भवेत् तदा क्रियायाः वचनं तेषां संज्ञापदानां मिलित्वा प्राप्तवचनानुसारं भविष्यति। यथा रामः रमेशश्च गच्छतः। राम एंड रमेश गो। रामः रमेशः भरतश्च गच्छन्ति। राम रमेशः एंड भरत गो। यदा द्वयाधिकं वा संज्ञा वा आङ्ग्लभाषायाम् और अव्ययेन युक्ता सन्ति, ते च सर्वे एकवचने, तदा क्रियायाः वचनम् एकवचने स्यात्। परं यदि संज्ञा भिन्नवचनानि युक्ताः तदा क्रियायाः वचनं क्रियाया अन्तिकस्था संज्ञानुसारेण भवेत्। यथा रमेश सुरेश वा गच्छतु। लेट रमेश और सुरेश गो। रमेशः वा बालका वः गच्छन्तु। लेट रमेश और बॉयज गो।
एवं यदा च एण्ड् इति अव्यययुक्तानि द्वे द्वयाधिकं वा भिन्नपुरुषयुक्तानि पदानि तदा मध्यमपुरुष प्रथमपुरुषयोः अपेक्षया उत्तमपुरुषस्य क्रिया स्यात्। मध्यमपुरुष प्रथमपुरुष एतयोः अपेक्षया उत्तमपुरुषस्य क्रिया स्यात्। तथा च प्रथमपुरुषस्य अपेक्षया मध्यमपुरुषस्य क्रिया स्यात्। यथा त्वम् अहं राम च पठिष्यामः। अत्र अहम् उत्तमपुरुष क्रिया उत्तमपुरुष संज्ञा अर्थे पठिष्यामः क्रिया प्रयोगं वर्तते। राम यू एंड आई शेल रीड। त्वं रामः च पठतम्। रमेश एंड यू रीड। परं यदि वा पदेन युक्तानि तर्हि क्रियाया अन्तिकस्था संज्ञानुसारेण पुरुषः स्यात्। यथा त्वं वा वयं वा पठिष्यामः। यू और वी विल रीड। वयं वा त्वं वा पठिष्यसि। वी और यू शेल रीड। अधुना विशेषण विशेषयोः समन्वयः द्रष्टव्यः। आङ्ग्लभाषायां विशेषणपदस्य प्रयोगं प्रायशः परिवर्तनं विना समानरूपेण भवति। तत् संज्ञापदस्य लिङ्ग वचन विभक्ति नापेक्षते। यथा गुड मैन, गुड टेबल, गुड हॉर्स, अथवा डार्क गर्ल्स, डार्क बॉय, डार्क क्लॉथ। परं संस्कृत भाषायां सर्वाणि विशेषणपदानि यथा कृदन्तानि सर्वनामानि सामान्यानि वा संज्ञापदानां विभक्ति लिङ्ग वचनानि अनुसरन्ते। यथा गच्छन्ति बालिका, परं गच्छन् बालकः। एवमेव का तृप्ति अथवा तत् सुखम्। कृष्णः बालकः, परं कृष्णा बालिका। कृष्णं वस्त्रं। पञ्च इत्यादयः नियत लिंग वचन युक्तानि संख्यावाचक विशेषण पदानि संज्ञापदानां परिवर्तनेन अपि यथावत् प्रयुज्यन्ते। यथा शतं ब्राह्मणा, 100 ब्राह्मण, शतं स्त्रियः, 100 विमेन्। यथा अहं कृष्णौ बालकम् अश्वं च अपश्यम्। I saw black boy and a black horse. अहं कृष्णौ बालकं बालिकां च अपश्यम्। I saw a black boy and a black girl. अहं कृष्णानि बालकं वस्त्रं बालिकां च अपश्यम्। I saw a black boy, a black piece of cloth and a black girl. यदा विशेष्य पुल्लिङ्गे तथा च स्त्रीलिङ्गे स्यात् तदा विशेषणपदं पुल्लिङ्गे भवति। यदा विशेष्य पुल्लिङ्गे स्त्रीलिङ्गे वा नपुंसकलिङ्गे च भवति तदा विशेषणपदं नपुंसकलिङ्गे भवति। एतत् चार्ट् पश्यतां। विशेष्य विशेषणं। यथा विशेष्य अस्ति तस्य एव विशेषणं लिङ्ग वचन कारक विभक्तानां प्रयोगं वर्तते। संख्यावाचक विशेषण विशेष्य समन्वयः पश्यामः। 1, 2, 3, 4 च संख्यानां लिङ्गानुसारं प्रयोगः स्यात्। यथा एकः बालकः, परं द्वे बालिके, न तु द्वौ बालिके, द्वे बालिके। त्रीणि फलानि, न तु त्रय अथवा तिस्र फलानि। फलानि नपुंसक लिङ्गमस्ति, अतः विशेषण अपि त्रीणि, त्रीणि फलानि। चत्वारः पुरुषा आदयः। पञ्चन् आरभ्य 18 पर्यन्तः संख्यावाचक शब्दाः बहुवचने एव प्रयुज्यन्ते। 29 आदयः स्त्रीलिङ्गे, 100 च नपुंसकलिङ्गस्य एकवचने एव प्रयुज्यन्ते। यथा 20 मनुष्याः, परं 100 ब्राह्मणाः। अधुना वाच्यनिरूपणं करिष्यामः। वाच्या
त्रयः कर्तृवाच्यः, कर्मवाच्यः, भाववाच्यः। कर्तृवाच्ये क्रिया कर्तारम् अनुसरति, यथा स गच्छति, ते गच्छन्ति। अत्र कर्तृवाच्ये कर्तुः पुरुषवचनानुसारे क्रियायाः पुरुषवचनं च भवति। कर्तृवाच्ये कर्तरि प्रथमा, कर्मणि च द्वितीया विभक्ति स्यात्, यथा बालकः पुस्तकं पठति। कर्मवाच्ये क्रिया कर्मम् अनुसरति। कर्तृवाच्ये क्रिया कर्तारम् अनुसरति, परम् अत्र क्रिया कर्मम् अनुसरति। अत्र कर्तरि तृतीया कर्मणि च प्रथमा स्यात्। ध्यातव्य, अत्र कर्तरि तृतीया विभक्ति, कर्मणि च प्रथमा विभक्ति स्यात्। तृतीय भेद भाववाच्ये कर्तरि तृतीया विभक्ति भवति, अयम् अकर्मक्रियायां भवति। अधुना वयं विभक्तय इति पठिष्यामः। विभक्तय द्विधा, कारक विभक्ति, उपपद विभक्तिश्च। कारक विभक्तयः संस्कृत भाषायां षट् कारकाः: कर्ता, करम, करण, संप्रदान, अपादान, अधिकरणः। कस्यचित् संज्ञापद क्रियापदयोः मध्ये ये सम्बन्धाः ते कारका कथ्यन्ते। सम्बन्धकारक न, यतः तस्य क्रियया सह प्रत्यक्षसम्बन्धो नास्ति। विभक्तय प्रयोगः: कर्म द्वितीया विभक्ति, यथा रामः गृहं गच्छति, राम गोज़ टू होम। करण कारकः तृतीया विभक्ति, रामः कलमेन लिखति, राम राइट्स विद अ पेन। चतुर्थी विभक्ति संप्रदान कारकः, ब्राह्मणाय धनं देहि, गिव मनी टू अ ब्राह्मण। पंचमी विभक्ति अपादान कारकः, वृक्षात् पत्राणि पतन्ति, लीव्स फॉल फ्रॉम द ट्री। सप्तमी विभक्ति अधिकरण कारकः, रामः आसने तिष्ठति, राम सिट्स ऑन अ सीट। अधुना उपपद विभक्तयः केषाञ्चित् अव्ययानां पदानां वा योगे विशेष विभक्तय प्रयोगः उपदिश्यते। एते उपपद विभक्तयः इति कथ्यन्ते। यत्र कारक विभक्ति उपपद विभक्तयोः उभयोः प्रयोगः संभवति, तत्र उपपद विभक्त्या प्रयोगः विहितः। अतः मध्यागतानां शब्दानाम् अनुवादं कर्तुं समये प्रथमम् उपपद विभक्तीनां प्रयोगं द्रष्टव्यं। तदनन्तरं शब्दानां क्रियया सह कीदृशः सम्बन्धः इति आकल्य ते विभक्तयः प्रोक्तव्याः। अतएव उपपद विभक्ति ज्ञानम् अनिवार्यम् आङ्ग्लभाषया संस्कृतभाषायाम् अनुवादं करणाय। प्रथमा विभक्ति कर्ताकारकः नॉमिनेटिव। कर्तृवाच्ये कर्तरि प्रथमा वर्तते, यथा रामः पठति, अहं गच्छामि। अनयोः वाक्ययोः रामः अहं कर्ता स्तः, अतः रामः अहं प्रथमा विभक्ति अर्थे प्रयुक्ते। कर्मवाच्ये कर्मणि प्रथमा भवति, रामेण पाठः पठ्यते। संबोधने प्रथमा भवति, हे राम पुस्तकं पठ। द्वितीया विभक्ति कर्मकारकः एक्यूजेटिव अथवा इंडिकेटिव केस। कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं स्यात्। कर्मणि द्वितीया स्यात्, यथा रामः रीड्स अ बुक, रामः पुस्तकं पठति, पुस्तकम्। अस्मिन् वाक्ये कर्ता कः? रामः। इदं कर्तृवाच्ये, अतः अत्र कर्तरि प्रथमा स्यात्, अतः रामः। रामः इति पदस्य पुरुषवचने के? प्रथम पुरुषः एकवचनं च। अथ वाक्ये क्रिया का? रीड्स। अस्य संस्कृत भाषायां धातु पठ अस्ति। क्रियाया कालः क? वर्तमानः।
अतएव लट् लकारे पट् प्रयोगः पठ् लट् लकार प्रथम पुरुष एकवचने रूपं भवति पठति। अतः राम पठति, राम रीड्स। कर्तु ईप्सिततमम् अस्ति पुस्तकं, तच्च एकम् ए बुक। अतः पुस्तक प्रातिपदिके द्वितीया विभक्ति एकवचनं स्यात्, रामः पुस्तकं पठति। गत्यर्थक धातूनां योगे द्वितीया भवति, यथा आई गो टू स्कूल, अहं विद्यालयं गच्छामि। विद्यालय पदे द्वितीया विभक्ति प्रयुक्ता। अधि उपसर्गपूर्वकं शी स्था अस् धातूनां योगे द्वितीया स्यात्। द किंग सिट्स ऑन अ सीट, नृपः आसनम् अधितिष्ठति, न तु आसने अधितिष्ठति इति आसनम् अधितिष्ठति, अथवा नृपः आसने तिष्ठति। उपपदं विभक्तयः उभयतः बोथ साइड्स, सर्वतः ऑल साइड्स, धिक् फाई अपॉन, उपरि उपरि अबव, अधो अधः बिलो, अध्यधि अभितः परितः अराउंड, समया निकषा नियर, हा वो, प्रति टुवर्ड्स, अंतरा बिटवीन, अंतरेण विदाउट इत्यादयः अव्ययानां योगे द्वितीया स्यात्। यथा उभयतः अव्यय ग्रामम् उभयतः वृक्षा सन्ति, ट्रीज आर ऑन बोथ द साइड्स ऑफ अ विलेज। तो उभयतः सह ग्रामं द्वितीयया प्रयोगः अस्ति। ग्रामं सर्वतः अभितः परितः वा वृक्षा सन्ति, ट्रीज आर अराउंड और ऑन ऑल द साइड्स ऑफ द विलेज। उप अनु अधि आ उपसर्गपूर्वकं वस् धातो योगे द्वितीया स्यात्। हरि लिव्स इन हेवन, हरि बैकुंठम उपवसति, अनुवसति, अधिवसति, आवसति वा। परम हरि बैकुंठे वसति, न तु बैकुंठम वसति। द्विकर्मक धातवः षोडश धातवः द्विकर्मकं स्यात्। ते सन्ति दुह याच पच दंड रुद्ध प्रच्छ ची ब्रू शास जी मथ मुश नि ह्री कृश वह। यदा एते धातवः कर्मवाच्ये प्रयुज्यन्ते तथा प्रथम द्वादश धातूनां गौणकर्मणि तथा च अंतिम चतुर्णां धातूनां प्रधानकर्मणि प्रथमा विभक्ति स्यात्, अपरे कर्मणि द्वितीया एव। यथा भिक्षुकः नृपं शतं याचते, कर्तृवाच्ये भिक्षुकेन नृपः शतं याच्यते, कर्मवाच्ये। अधुना कारकः तृतीया विभक्ति करणकारकः इंस्ट्रूमेंटल। करणकारकः क्रियासिद्धौ प्रकृष्ट उपकारकं करणसंज्ञा स्यात्, यस्मिन् च तृतीया विभक्ति भवति। यथा रामः कन्दुकेन क्रीडति, राम प्लेज विद अ बॉल। क्रीडन क्रियायाः सिद्धौ कन्दुक प्रकृष्ट उपकारकं साधनम्, अतः करणकारकः। यत्र अंग विकारः तत्र तृतीया स्यात्। स शिरसा खलवाटः अस्ति, ही इज बाल्ड फ्रॉम हेड। स पादेन पंगु अस्ति, तृतीया विभक्त्या प्रयोगम् अस्ति। कर्म वाक्ये कर्तरि तृतीया स्यात्। यथा रामेण पुस्तकं पठ्यते, अ बुक इज रेड बाय राम। आंग्ल भाषायां कर्मवाच्ये वर्तमानकालाय कर्मणः प्रथमं स्थानं, तदा इज आर क्रियायाः थर्ड फॉर्म, तदा बाय शब्द अन्ते च कर्ता प्रयुज्यते। भूतकालाय कर्मणः प्रथम स्थानं, तदा वॉज वर क्रियाया थर्ड फॉर्म च, तदा बाय अन्ते च कर्ता
भविष्यत्कालाय कर्मणः प्रथमं स्थानं, तदा विल् बी शैल् बी क्रियाया थर्ड फॉर्म च, तदा बाय अन्ते च कर्ता। तदनन्तरं पृथक्, विना, नाना, अव्ययपदै योगे द्वितीया, तृतीया, पंचमी स्यात्। यथा अपार्ट फ्रॉम राम हाउ कैन सीता लिव, रामेण, रामम, रामात् वा, पृथक्, विना, नाना वा सीता कथं जीवति। तुल्यार्थका तुल्य, सदृशः, समं शब्दानां योगे तृतीया, षष्ठी वा स्यात्। यथा रमेश इज लाइक राम, रमेशः रामेण, रमेशः रामेण रामस्य वा तुल्यः अस्ति, या रमेशः रामेण रामस्य समम् अस्ति, अथवा रमेशः रामेण रामस्य वा सदृशः अस्ति। अलम् इति अव्ययेन सह तृतीया स्यात्। यथा अलम कोलाहलेन, अलम परिश्रमेण, स्टॉप मेकिंग नॉइज इत्यादयः। सह, साकं, सार्धं, समम् आङ्ग्लभाषायां विद शब्दानां योगे तृतीया स्यात्। यथा सीता रामेण सह वनम् अगच्छत्, सीता रामेण साकं वनम् अगच्छत्, अथवा सीता रामेण सार्धं वनम् अगच्छत्, सीता went to the forest with Ram। अस्मिन् वाक्ये कर्ता कः? सीता। कर्तरी प्रथमा स्यात्, अतः सीता प्रथम पुरुष एकवचने। अत्र क्रिया का वेंट, संस्कृत भाषायां गम धातु। तदनन्तरं कालः कः? भूत, अतः लङ् लकार। गम धातु लङ् लकार प्रथम पुरुष एक वचने रूपं भवति अगच्छत्, अतः सीता अगच्छत्। अधुना कुत्र? टू द फॉरेस्ट। यतः गत्यर्थक धातु अस्ति गम, अतः द्वितीया विभक्ति स्यात्। केन सह? विद whom? विद राम। सह शब्दस्य योगे तृतीया स्यात्, अतः रामेण सह। तर्हि अनुवादः भवति सीता रामेण सह वनम् अगच्छत्। दिव् धातुः करणे तृतीया, द्वितीया वा स्यात्। यथा दुर्योधन अक्षय अक्षान् वा दीव्यति, दुर्योधन प्लेज विद डाइस। लक्षणवाचक पदैः सह तृतीया स्यात्। यथा स पुस्तकै छात्रः प्रतीयते। प्रयोजनवाचक किम, अर्थ, प्रयोजनम आदि पदैः सह तृतीया विभक्ति स्यात्। यथा दुर्जनेन किम प्रयोजनम। अधुना चतुर्थी विभक्ति संप्रदान कारक डेटिव। दानस्य कर्मणा यम अभिप्रैति स संप्रदान संज्ञः स्यात्, यस्मिन् चतुर्थी विभक्ति भवति। यथा स विप्राय गां ददाति, he gives cow to a brahman। रुच, to be fond of। क्रुद्ध, कुप, to be angry with। द्रुह, to injure। स्पृह, to yearn। धातुभिः योगे चतुर्थी स्यात्। यथा रामाय दधि रोचते, राम is fond of curd। स शत्रुवे क्रुध्यति, कुप्यति, द्रुह्यति वा, he is angry with the enemy। माता पुत्राय स्पृहयति, mother yearns for a son। हित, कुशल आदिभिः योगे अपि चतुर्थी स्यात्। यथा रामाय हितं कुशलं वा भूयात्। नमः salutation, स्वस्ति blessings, स्वाहा and स्वधा च used in offering oblations to gods and mains respectively।
अलम इक्वल टू अ मैच फॉर। ए भी शब्दै योगे अपि चतुर्थी स्यात्। यथा दैत्येभ्यो हरिः अलम्, इंद्राय नमः, प्रजाभिः स्वस्ति, अग्नये स्वाहा, पितृभ्यः स्वधा। पंचमी विभक्ति अपादानकारकः एब्लेटिव इति आङ्ग्लभाषायाम्। अपाये यद् ध्रुवं कारकं तत् अपादानं स्यात् यस्मिन् पंचमी विभक्ति। यथा वृक्षात् पत्रं पतति, a leaf is falling down from a tree. जुगुप्सा hatred, विराम cessation and प्रमाद deviation अर्थक धातु भी योगे पंचमी स्यात्। यथा पापाद जुगुप्सते, he hates sin. स अध्ययनात् विरमति, he ceases from studies. भी रक्ष अर्थक धातु भी योगेन पंचमी स्यात्। यथा बालकः कुक्कुरात् बिभेति, a boy is scared of a dog. माता बालकं सर्पात् त्रायते, the mother saves the boy from a snake. यस्मात् अधीते तस्मिन् पंचमी स्यात्। यथा आचार्यात् अधीते। हेतौ पंचमी स्यात्। यथा धर्माचरणात् पूजितः, रिस्पेक्ट ऑन अकाउंट ऑफ मॉरल कंडक्ट। तर इयसुन् इति तुलनार्थक प्रत्ययोः वर्तमाने सति यस्मात् तुलना भवति तस्मिन् पंचमी स्यात्। यथा राम रमेशात् चतुरतरः, राम इज क्लेवरर देन रमेश। जन भू अधि ई वारण अर्थक धातु भी योगेन पंचमी स्यात्। यथा प्रजापतेः लोकः जायते, द वर्ल्ड ओरिजिनेट्स फ्रॉम गॉड। गंगा हिमालयात् प्रभवति, प्र उपसर्ग पूर्वक भू धातु प्रभवति। रिवर गेंजेस ओरिजिनेट्स फ्रॉम द हिमालयाज। कृषकः क्षेत्रेभ्यः गां वारयति। अन्य पर डिफरेंट और अदर देन आंग्ल भाषायाम इतर अदर देन ऋते विदाउट दिशावाचक शब्द दूर फार ऑफ, अंतिक नियर, पृथक सेपरेट, विना विदाउट, प्रभृति और आरभ्य बिगिनिंग फ्रॉम, अनंतरम जस्ट आफ्टर, परम नेक्स्ट। ए भी योगे पंचमी स्यात्। यथा रामात् अन्यः क रक्षक अस्ति। अधुना षष्ठी विभक्ति संबंधकारकः जेनेटिव। मुख्यतः संबंधकारकः द्वयो पदयो पारस्परिक संबंध ज्ञानार्थं प्रयुज्यते, न पदानां क्रियया च संबंध बोधनार्थम्। अतः कारकः अपि न कथ्यते। एन् प्रत्यांत यथा दक्षिणेन उत्तरेण आदयः द्वितीया षष्ठी वा विभक्तौ प्रयुज्यन्ते। यथा ग्रामं ग्रामस्य वा दक्षिणेन, साउथ ऑफ अ विलेज। दूर डिस्टेंट, अंतिक क्लोज्ड शब्दयो वर्तमाने पंचमी षष्ठी वा स्यात्। यथा ग्रामस्य ग्रामात् वा दूरे, अंतिके वा वनम। ए फॉरेस्ट इज एट ए डिस्टेंस और नियर टू अ विलेज। हेतु सह प्रयुक्तः सर्वनाम्नी षष्ठी स्यात्। यथा कस्य हेतु, फॉर whom। तस् प्रत्ययान्त दिशावाचक पदै एतादृशै च अव्ययै यथा उपरि, उपरिष्टात्,
अध, अधस्तात्, डाउन और बिलो आंग्ल भाषायां, पुरः, पुरस्तात्, बिफोर, इन फ्रंट आंग्ल भाषायां, योगे अपि षष्ठी विभक्ति स्यात्। यथा ग्रामस्य दक्षिणतः, टू द साउथ ऑफ द विलेज, तरुणाम् अध, अंडर द ट्रीज आदयः। सप्तमी विभक्ति अधिकरण कारकः लोकेटिव आंग्ल भाषायां, कर्तृ कर्मभ्यां तन्निष्ठ क्रियायाः आधार कारक अधिकरणं स्यात्। अधिकरणे सप्तमी स्यात्। यथा स आसने उपविशति, he sits on the seat। आसक्त, addicted to आंग्ल भाषायां, व्यापृतः, engaged आंग्ल भाषायां, कुशल, निपुण, शौंड, एक्सपर्ट आंग्ल भाषायां, इत्यर्थक पदैयोगे सप्तमी स्यात्। यथा स देश सेवायां व्यापृतः, स अक्षेषु कुशलः, निपुणं, शौंढः वा। यं प्रति साधु वेल बिहेव्ड आंग्ल भाषायां, असाधु इल बिहेव्ड आंग्ल भाषायां वा स्यात्, तस्मिन् सप्तमी भवेत्। यथा रामः रमेशे साधु अस्ति, अथवा रामः रमेशे असाधु अस्ति। राम इज वेल बिहेव्ड और इल बिहेव्ड विद रमेश। तदनन्तरं रम, स्नेह, अनुरंज, अभिलष एभिः योगेभिः सप्तमी स्यात्। यथा पिता पुत्रे स्नेह्यति, द फादर लव्स सन। पिता पुत्रे अभिलषति, द फादर wants a son। वृत्त, टू एक्ट आंग्ल भाषायां, व्यवहृ, टू बिहेव आंग्ल भाषायां, अस, मुच, क्षिप, टू थ्रो आंग्ल भाषायां, योगे सप्तमी स्यात्। यथा स मयि बाणान् क्षिपति, he throws arrows on me। दूर अंतिक पदयो षष्ठी सप्तमी वा स्यात्। यथा वनस्य दूरे अंतिके वा देवालयम् अस्ति, a temple is far away or near the forest। वाक्ये यत्र तम इष्ठन् प्रत्ययाः प्रयुक्ताः सन्ति in the sense of superlative, तत्र षष्ठी सप्तम्योः वा बहुवचनस्य प्रयोगः भवति। यथा हिमालयः पर्वतानाम् उच्चतमः, अथवा हिमालयः पर्वतेषु उच्चतमः। The Himalayas are the highest among mountains। कवीनां कालिदासः श्रेष्ठः, अथवा कविषु कालिदासः श्रेष्ठः। कालिदास is the best among poets। प्रातः काल, सायंकाल, शैशव इत्यादि काल बोधक शब्देषु सप्तमी विभक्ति स्यात्। यथा रामः प्रातः काले विद्यालयं गच्छति, राम goes to the school in the morning। रामः सायंकाले पठति, राम studies in the evening इत्यादयः। उपसंहारः। अतः अस्य पाठस्य अध्ययनान्तरं संस्कृतभाषायाः आङ्ग्लभाषायाम् अनुवादविधिः का इति अस्य सामान्यज्ञानं, वाक्ये क्रियापदस्य पुरुषवचनयोः प्रयोगपरिज्ञानं, कर्ताक्रिययोः च समन्वयविधि, वाच्यानां प्रयोगस्य ज्ञानम् अपि अभवत्। उपपद, कारक, विभक्तीनां प्रयोगविधिं च ज्ञातं भवति। इत्थम् आङ्ग्लभाषायाः
संस्कृतभाषायां च आङ्ग्लभाषायाः अनुवादविधिः समाप्ता। धन्यवादः।